आचार्य द्वितीय खंडे साहित्य विभागे तृतीय प्रश्नपत्रम काव्य प्रकाश नवमोल्लासे शब्दालंकार विवेचनम 10वां भाग है। डॉक्टर सीताराम शर्मा, प्राचार्य विभागाध्यक्षस्य राजकीय धूलेश्वर आचार्य संस्कृत महाविद्यालय मनोहरपुर जयपुरम। तद्दोषो शब्दार्थो सगुणावनलंकृति पुनः क्वापि काव्य लक्षणे अंतिमो विशेषण है अनलंकृति इति प्रदत्तम मम्मटे। अस्याभिप्रायमिदं यत् साधारणतः सालंकार शब्दार्थ है काव्ये प्रयुक्त है भवितव्य है, किंतु यत्र रसादीनां स्पष्टं प्रतीति भवेत् तत्र कदाचित् अलंकार रहितयो शब्दार्थयो सति न काव्यत्व हानि। अतएव लक्षणस्य व्याख्याकरणेन अलंकाराणां निरूपणम् अवश्यं भवेत्। तत्र अलंकार संबंधः शब्दार्थाभ्यां सह दर्शितम्। अतएव अलंकाराणां भेदद्वयम् शब्दालंकारार्थालंकारौ इति स्वीकृतो। आचार्येण नवमोल्लासीय शब्दालंकाराणां निरूपणं प्रस्तुतम्। अलंकार लक्षणम् अत्र कृतम् अलंकरोति। अलंकरोति इति अलंकार है। अस्य शब्द व्युत्पत्ति शब्द व्युत्पत्त्याः शरीरं विभूषयन्ति ये ते अलंकाराः। शरीरं विभूषयन्ति ये एते अलंकाराः। यथा कटककुण्डलादिवत् तथैव काव्ये अनुप्रासोपमा यमकादयः काव्य शरीरभूत शब्दार्थम अलंकुर्वन्ति। काव्य शरीरभूत शब्दार्थौ काव्यस्य शरीर रूपेण व्यवह्रियते। शब्दार्थम अलंकुर्वन्ति ये अलंकाराः। अलंकारस्योत्कर्षाधायकान् इति तत्वानि अर्थात अलंकारा उत्कर्षाधायक तत्वानि स्वीकृतानि न तो जीवनाधायकानि स्वरूपाधायकानि वा। अर्थात जीवनाधायकानि वा स्वरूपाधानायकानि वा इति न सन्ति, तथापि केवलम उत्कर्षं कुर्वन्ति इत्यर्थः, न तो स्वरूपं वा स्वरूपस्य उत्पत्ति कुर्वन्ति इति। यद्यपि अलंकार विहीनोपि जनः मनुष्य है, तथापि अलंकार युक्तो अधिको उत्कृष्टः गण्यते। अलंकार रूपेण अधिक उत्कृष्टः इति। काव्ये एतेषां स्थिति अपरिहार्या नास्ति। एतेषां स्थिति अपरिहार्या नास्ति, आवश्यकी नास्ति। यदि अलंकाराणाम् उपस्थितिः भवति तर्हि शोभनं वर्तते, यदि न भवति तर्हि नास्ति काव्यत्वहानि। अर्थात उत्कर्ष रूपकाः एव केवलं, स्वरूपाधायकाः नास्ति। अतएव एते अस्थिरधर्माः अलंकाराः काव्यस्य न स्थिरधर्माः अपितु अस्थिरधर्माः वर्तन्ते। अस्थिरधर्माः मन्यन्ते काव्यस्य इति। अयमेव गुणालंकारयो भेदः वा गुणालंकारयो मध्ये भेदकं तत्वं किं स्थिरधर्माः गुणाः अस्थिरधर्माः
अलङ्कारः इति। यथा कथितं च उपकुर्वन्ति तं सन्तं ये अंगद्वारेण जातुचित। उपकुर्वन्ति तं सन्तं ये अंगद्वारेण, सहायक रूपेण, अंग रूपेण, न तो अंगी, प्रधान रूपेण न सन्ति अपितु सहायक रूपेण, गौण रूपेण, जातुचित कदाचित, अत्यंत आवश्यकता नास्ति, भवेत् इति शोभनं, न भवेत् इति शोभनं। हारादिवद अलङ्कारास्ते अनुप्रासोपमादयः। यथा हारादयः अलङ्काराः नारीणाम् अङ्गेषु शोभां वर्धन्ते, तथैव अनुप्रास उपमादयः काव्यस्य शोभावर्धकाः उत्कर्षाधायकाः च इति अस्य अभिप्रायं वर्तते। साहित्यदर्पणे अपि अलङ्कारलक्षणम् उक्तं। कथं? शब्दार्थयो स्थिराः ये धर्माः शोभातिशायिनः रसादीनामुपकुर्वन्तो अलङ्कारास्ते अंगदादिवत्, तद अंगदादिवत्। अर्थात ये शब्दार्थियों अस्थिराः धर्माः शोभातिशायिनः अर्थात शोभावर्धकाः अतिशय वृद्धिं करोति शोभायाः इति। रसादीनाम् उपकारं कुर्वन्ति इति ते अलङ्कारः। अंगदादिवत्, अंगसदृशादि। किंतु अलङ्काराणां काव्यस्य अस्थिर धर्मत्व सिद्धांतो न सर्वमान्यः। सर्वमान्य सिद्धांतो नास्ति यत् अलङ्काराः अस्थिर धर्माः। केचन आचार्याः मन्यन्ते, केचन आचार्याः न मन्यन्ते। अयं तु केवलं ध्वनिवादी संप्रदायस्य दृष्टिकोणः। अयं दृष्टिकोणः तु केवलं ध्वनिवादी संप्रदायस्य। अलङ्कार संप्रदाय मतेन तु अपरिहार्यतत्वं स्वीकृतम् अलङ्काराणाम् अनिवार्यत्वम् इति अलङ्कार संप्रदायस्य मतं वर्तते। तेषां मते अलङ्काररहित काव्यस्य कल्पना एतादृशी स्थिति यथा उष्णत्वरहित अग्निवत्। अर्थात अग्नि उष्णतायाः अभावो यदि वर्तते तर्हि अग्निकल्पना न क्रियते। तथैव अलङ्कारविहीन काव्यस्य कल्पना न स्वीकृता। अलङ्काराचार्य सिद्धान्ते अर्थात उपहास योग्यः उष्णत्वरहिताग्निवत् उपहास योग्यः अनेनैव जयदेवेन चंद्रालोके कथितम्। जयदेवेन चंद्रालोके किं कथितम्? अंगीकरोति ये काव्यं शब्दार्थानवलंकृति असो न मन्यते कस्मात् अनुष्णम अनलंकृति। अर्थात ये शब्दार्थौ अनलंकृतिं स्वीकुर्वन्ति ते अनुष्णम अनलम स्वीकुर्वन्ति। अर्थात दाहरहिताग्नि इति। अतः तेन न स्वीकृतं जयदेवन चंद्रालोके। अलङ्काराणां विभाजकतत्त्वानि प्रायः सर्वे आचार्याः शब्दार्थौ काव्यशरीरं मन्यन्ते। शब्दार्थौ काव्यशरीरम् इति स्वीकुर्वन्ति सर्वे आचार्याः। अलङ्काराः शरीरस्य शोभादायकाः। अलङ्काराः शोभावर्धकाः शरीरस्य। अतएव काव्ये शब्दार्थयोः उत्कर्षाधायकानां तत्त्वानाम् अभिधानम् अलङ्कारो उत्कर्षाधायकानां तत्त्वानाम् अभिधानम् एव अलङ्कारः इति स्वीकुर्वन्ति आचार्याः। अथवा
अलंकारस्य आधारः शब्दार्थौ, अतः आधारेणेतेन शब्दालंकारः अर्थालंकारः द्वयो मिश्रणत्वेन उभयालंकारः इति त्रिधा अलंकाराः स्वीकुर्वन्तः। शब्दालंकारः अर्थालंकारः अन्यो मिश्रणेन उभयालंकारः इति त्रिधालंकारः त्रिप्रकारकः अलंकारः स्वीकुर्वन्ति आचार्यः। अन्योर्भेदः शब्दस्य परिवर्तनसहत्वेन परिवर्तनासहत्वेन वा आश्रितः अस्ति। यत्र शब्दस्य परिवर्तनेन पर्यायशब्दस्य प्रयोगे एकस्य शब्दस्य प्रयोगं कृतं तस्य स्थाने परिवर्तनेन पर्यायशब्दस्य यदि प्रयोगं कृतं सति अलंकार नैव भवति। यदि शब्दस्य परिवर्तनेन वा पर्यायशब्दस्य प्रयोगेन अलंकारः नैव भवति तत्र शब्दवशात् तत्र अलंकारस्य कारणं किं? निश्चित शब्द है, अतः शब्दवशात् विशेष रूपेण अलंकार स्थिति भवति। एतादृशी स्थिति सन् शब्दालंकारो कथितव्यो। शब्दाधारितः शब्दस्य आधृत्येन अलंकार यदि भवति तर्हि शब्दालंकारः। यदि शब्दस्य पर्यायः तत्र शब्दस्य पर्याय शब्दस्य प्रयोगं यदि क्रियते तर्हि अलंकारः नष्टः भवति इत्यर्थः। अतः तत्र शब्दविशेषेणैव अलंकारः भवति, तत्र शब्दालंकारः। अनेनैव यत्र अलंकारः नैव शब्दाश्रितः, पर्याय शब्दः चलति, एकः शब्दः चलति तस्य पर्यायः चलति, तथापि अलंकारस्य हानि नास्ति। यदि अलंकारः नष्टः न भवति यदि तर्हि अर्थालंकारः। यत्र अलंकारः नैव शब्दाश्रितः अर्थात शब्द परिवर्तनेनापि पर्यायश्रिते सति अलंकारस्य तत्र से अर्थालंकारः भवेदिति वाच्यम्। ये शब्द परिवृत्तिं सोढुं नैव समर्था, शब्द परिवृत्तिं सोढुं नैव समर्था यदि स शब्दालंकारः, तथा ये शब्द परिवृत्तिं सोढुं समर्थ भवेत् स अर्थालंकार। शब्द परिवर्तनस्य क्षमता यदि स्वीकरोति तर्हि अर्थालंकारः, यदि शब्द परिवर्तनस्य क्षमता न स्वीकरोति तर्हि शब्दालंकारः। अनेनैव तयोर्भेदोऽयम्। अलंकाराणां संख्याविमर्शः। तेषां संख्यामध्ये महद्भेदो जायते। मम्मटेन एकषष्टि इति अर्थालंकारः स्वीकृतः मम्मटाचार्येण। शब्दालंकारे वामनादिनः केवलम् अनुप्रासयमको गणना कृता, किंतु मम्मटेन ताभ्यां सह वक्रोक्ति श्लेषः चित्रं पुनरुक्तवदाभासः इति शब्दालंकाराः स्वीकृताः। श्लेषः चित्रं पुनरुक्तवदाभासः इति शब्दालंकाराः स्वीकृताः। अनेनैव षट् शब्दालंकाराः सन्ति। अनुप्रास यमको वक्रोक्ति श्लेषः चित्रं पुनरुक्तवदाभास इति मम्मट मतेन। अत्र श्लेष पुनरुक्तवदाभासयो विषये भेदः प्राप्यते। कथम? अलंकार सर्वस्वकार रूयकः पुनरुक्तवदाभासम अर्थालंकारे स्वीकरोति। एक भिन्न स्थिति। मम्मट विश्वनाथ शोभाकर मिश्रादयः शब्दालंकारे मन्यन्ते, अर्थात पुनरुक्तवदाभासे भिन्न भिन्न मतानां स्वीकृति। श्लेषस्य सभंगाभंगो भेदद्वयं प्राप्तो अत्र मतेक्यं नैव प्राप्यते।
यथा रूयकादयः केचन सभंगश्लेषः शब्दालंकारो प्रभंगश्लेषः अर्थालंकारः इति स्वीकुर्वन्ति। अपरे च कुवलयानन्दकारः अप्पयदीक्षितादयः उभयोः श्लेषयोः गणनाः अर्थालंकारे एव कुर्वन्ति। मम्मटादयः द्वयोर्श्लेषयोः गणनाः शब्दालंकारे स्वीकुर्वन्ति। अनेन प्रकारेण भिन्नभिन्नमतानि सन्ति। मम्मटमतेन यत्र शब्दपरिवर्तनेन द्वितीयार्थस्य प्राप्ति प्रतीति वा भवेत् स अर्थश्लेषः तयोर्द्वयोः श्लेषयोः स्थित्या भिन्नः वर्तते। कथं? मम्मटमतेन षड् शब्दालंकाराः एकषष्ठी च अर्थालंकाराः अनेनैव एक च उभयालंकारो इति संख्या सन्ति। शब्दालंकारेषु वक्रोक्ति अनुप्रास यमक श्लेष चित्र पुनरुक्तवदाभास इति षट् शब्दालंकाराः सन्ति। काव्यप्रकाश टीकाकारेण सोमेश्वरेणोक्तं षट् शब्दालंकाराः यथा वक्रोक्तिरप्युनुप्रासो यमकं श्लेष चित्रके पुनरुक्तवदाभासः शब्दालंकृतयस्तु षट् सरस्वती कंठाभरणे एतादृशानां 24 अलंकाराणां नामावली प्रस्तुता। अन्या यान शब्दालंकाराः मन्यन्ते किंतु शब्द परिवृत्य सहिष्णुत्वाभावात् लक्षणाभावेन शब्दालंकारस्य तान् शब्दालंकारा स्वीकरणं नोचितम्। यथा पठन्ति शब्दालंकारान् बहुनन्यान् मनीषिणः परिवृत्ति सहिष्णुत्वात् न ते शब्दैकभागिनः इत्युक्तम्। शब्दालंकारेषु वक्रोक्ति अलंकारः अलंकारस्यास्य लक्षणमिदं मम्मटेनोक्तं यदुक्तमन्यथा वाक्यं मन्यथान्येन योज्यते यदुक्तम् अन्यथा वाक्यम् अन्यथा अन्येन योज्यते इति। श्लेषेण काक्वा वा ज्ञेया सा वक्रोक्तिस्तथा द्विधा वक्रोक्ति अर्थात वक्रोक्ति प्रकारद्वयम् एका श्लेषेण द्वितीया काक्वाक्षिप्तेन। यह वक्तृणा अन्य प्रकारेणैव अन्यार्थे वा कथितं वाक्यं बोधया श्रोत्रिणा वा श्लेषवशात् अर्थात द्वयार्थक शब्देन काकुध्वन्या भिन्नकंठी ध्वनिधीरै काकुरित्यभिधीयते अर्थात भिन्नकंठ ध्वनिधीरै काकु इति अभिधीयते इति ध्वनिकारेण। अन्य प्रकारेण वक्ताभिप्रायात् भिन्नार्थम अर्थावबोधनं क्रियते स वक्रोक्ति अलंकारो शब्दालंकार इति ज्ञायते। द्विधानेनैव वक्रोक्ति श्लेष वक्रोक्ति एका अप्राश्च काकु वक्रोक्ति च। श्लेष वक्रोक्ति परस्परम उभयो जनयो संवादः भवति। कथं? वक्ता श्रृंगारपरक भावेन संवादं करोति अपरो जनः तस्यार्थं वीरपरकं बोधयति। अनेन अन्यार्थपरकवाक्यस्यान्यार्थः ज्ञात्वा यह संवादः भवति तदा वक्रोक्त्या उदाहरणं भवति। यथा नारीणामनुकूलम् आचरसि चेज्जानासि कश्चेतनो वामानां प्रियमादधाति हितकृन्नैवाबलानां भवान् युक्तं किं हितकर्तनं ननु बलाभाव प्रसिद्धात्मनः सामर्थ्यं भवतः पुरन्दरमतच्छेदं विधातुं कुतः। अत्र चेत् नारीणाम् अनुकूलम् आचरणं करोसि त्वम् इति पदमेकम्
किंतु तर्हि बुद्धिमान ज्ञायते। नारीणाम अनुकूल आचरणं करोसि त्वं तर्हि तुम बुद्धिमान भवति त्वम्। अत्र नारीणां पद है वक्तानुसारं स्त्रीवाचको अस्ति। नारी इति स्त्री इत्यर्थ है, स्त्रीवाचको अस्ति। किंतु अपरः जनः द्वितीय जनः अस्य पदस्य अर्थ है नारीणाम इति न प्लस अरीणाम, अर्थात न अरीणाम, अरीणाम इति शत्रूणाम अनुकूल आचरणम, न अरीणाम अनुकूलम आचरणम। अत्र नारीणाम अनुकूलम आचरणम इत्यर्थ नास्ति, अपितु न अरीणाम शत्रूणाम अनुकूलम आचरणम इति। न करोति भवान इति आशयेन वक्ताया कथनस्य उत्तरं ददाति अपरः जनः। कै चेतनः वामानाम, अत्र वामा स्त्री इत्यर्थ है, किंतु अपरः जनः अस्य अर्थ है विपरीतानाम शत्रूणां। वामानाम अस्य पदस्य अर्थ है विपरीतानाम अर्थात शत्रूणां वा प्रियमाचरणम अनुकूल कार्यं करोति न कोपि इत्यर्थ है। तत्तु अहमेव कथम एतादृशम् आचरणं करोमि। शत्रूणां कृते प्रियम् आचरणं कै करोति, कोऽपि न करोति। शत्रु इति शत्रु वर्तते, अतः तद् प्रतिकूलम् आचरणं ये सर्वे कुर्वन्ति, अतः अहं कथम अनुकूल आचरणं करोमि इत्यर्थः। किन्तु अत्र वामानाम् इति स्त्रीपदस्य अर्थे न स्त्री अपितु विपरीतार्थानाम् अर्थात विपरीतानां शत्रूणाम् इत्यर्थः। प्रथम वक्ता स्त्रीणाम् अधीने नैव भवितुम् इच्छति इति मत्वा न तु शत्रूणां पुनः शत्रूणाम् अधीने न भवति इति पुनः पृच्छति। किं भवान् अबलानां प्रियं कर्तुम् हितकारी नास्ति। अबलानाम्, अत्र अबलानाम् इति पदस्य अर्थः स्त्री नास्ति, अपितु अबलानां बलहीनानां वा। अत्र वक्तृणा अबलानां हितकृतपदस्यार्थे या पदस्यार्थ हित कर्तुम अर्थे कथितुम, किंतु अपरेण अस्यार्थ दुर्बलानां हितं कृन्तति, अर्थात हितं कृन्तति दुर्बलानां, दुर्बलजनानां हितं कृन्तति अर्थात विनाशयति इत्यर्थे। अथवा भवान् दुर्बलानां हितनाशको नास्ति इति मत्वा प्रश्नस्यास्यो उत्तरं ददाति। बलविहीनस्य दुर्बलस्य हितविनाशं किम् उचितं नास्ति इति उचितम् इत्यर्थः। अर्थात बलविहीनस्य दुर्बलस्य हितस्य नाशं उचितं नास्ति इत्यर्थः। पूर्ववक्तृणा बलाभाव प्रसिद्धात्मनः इति पदस्य प्रयोगं दुर्बलम् इति कृतं, किंतु अपरेण अस्यार्थ है बल नामना असुर विशेषण। अत्र बलाभाव इति बलस्य अभाव है, बलस्य अत्र दुर्बलम इति न, बलाभाव न तो दुर्बलम अपितु बल नामना असुरस्य विशेषस्य अर्थ है। तस्य अभावे अर्थात तस्य मारणेन वा प्रसिद्ध है। बल नामना असुरस्य वधेन मारणेन वा प्रसिद्ध है इंद्र है। इंद्रो वा इत्यार्थम अवबोधयति स, अर्थात शक्रस्य इंद्रस्य। बलाभाव बल नामना राक्षसस्य नाशं कृत्वा प्रसिद्ध है इंद्र इत्यर्थ है। अत्र शक्रस्य हितनाशनम उचितम किम नोचितम, अर्थात इंद्रस्य हितनाशनम अनुचितम इति मत्वा अतएव नैव करोम्यहम् अहम इंद्रस्य अहितं नैव कर्तुम् इच्छामि इति। अपरवक्तृणा कथिताभिप्रायेन प्रथम वक्ता पुनः पृच्छति, भवान शक्र विनाश कर्तुं समर्थो किम? किं भवान इंद्रस्य हितनाशकं कर्तुं समर्थो अस्ति किल इति पुरंदरं मतच्छेदं विधातुम् इति पदेन। अनेन प्रकारेण परस्परं संवादे श्लेषेन अर्थभिन्नत्वेन वक्रोक्ति भवति प्रथम भेद रूपेण। द्वितीया वक्रोक्ति अभंग श्लेषेन वक्रोक्ति। अहो केनेदृशी बुद्धि
दारुणा तव निर्मिता त्रिगुणा श्रूयते बुद्धिर्न तु दारुमयी क्वचित्। आश्चर्यमिदं यत् दारुणा निर्दयी ब्रह्मा तव इत्थं कठोर बुद्धि निर्मितवान्। अत्र वक्ता दारुणापदस्य प्रयोगं पारुष्यं न तु काष्ठ इत्यर्थे पारुष्यं कठोरम अर्थे करोति, किंतु अपरो जनः दारुपदस्य अर्थो काष्ठं काष्ठ इत्यर्थे ज्ञायति। सांख्य दर्शने सत्वरजतमादि त्रिगुणा बुद्धि कथिता न तो काष्ठेन निर्मिता। अत्र वक्तृणा पारुष्य अर्थे प्रयुक्त दारुणा पदस्य भिन्नार्थ है। काष्ठेन प्राप्ते पदस्य भंगत्वं नैव प्राप्नोति। काष्ठेन प्राप्ते पदस्य भंगत्वं नैव प्राप्ते, अतएव अभंग श्लेषोदाहरणम्। द्वितीया काकुवक्रोक्ति। भिन्न कंठध्वने अर्थ भिन्नत्वं प्राप्ते सति काकुवक्रोक्ति भवति। अर्थात कंठस्य ध्वने उच्चारणेन यदि अर्थस्य भिन्नता प्राप्यते तत्र काकुवक्रोक्ति ध्वनि काकुवक्रोक्ति रूपेण अलंकारः वर्तते। यथा उदाहरणं गुरुजन परतंत्रतया दूरतरं देशम् उद्यतो गन्तुम् अलीकुल कोकिल ललिते न्यस्यति सखी सुरभिसमये असौ। हे सखी किं सुरभिसमये न आगतोसि? अवश्यमेव आगतोसि इति कंठध्वनेन। किं नागमिष्यति इति कंठध्वने अवश्यमेव आगमिष्यति इति ध्वनिरूपेण कथितम्। अत्र काकुवक्रोक्त्या उदाहरणम् इति अलम्।